भूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणन्तमालम् अङ्गीकृताखिल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने तत्र पाप्रणिहितानि गता गतानि मादृशा मधुकरीव महोत्पलेया सा मे श्रियन् सागरसम्भवायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् केकरस्थित कनीलिक पक्ष्म नेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनाय बाह्वन्तरे मधुजितश्रितकौस्तुभेय हरावलीव हरिनीलमयी विभाति कामप्रदा कमलालयाः कालाम्बुदालि ललितोरसि कैटभारेः धाराधरे स्फुरति या, या तटिदङ्गने वा मातुः समस्त जगता महनीय मूर्तिः भद्राणि मे दिशतु मतः खलु यत् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्थम् मन्दालसञ्च मकरालय कन्यकायाः विश्वामरेन्द्र पद विभ्रमदान आनन्द हेतुरधिकम् मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्थम् इन्दिवरोदर सहोदरमिन्दिरायाः यया दयार्द्र दृष्ट्या त्रिविष्टपपदम् सुलभम् लभन्ते दृष्टिः प्रहृष्ट कमलोदर दीप्तिरिष्टा पुष्टिं कृषिष्ट मम पुष्कर विष्टराय दद्यादयानुपवनो द्रविणाम्बुधारा अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्मघ ैली नयनाम्बुवाः गीर्देवतेति गरुड्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थिति प्रलय केलिषु संस्थितायै तस्यैलवस्त्रिभुवनैक गुरोस्तरु नमोस्तु शुभकर्मफल प्रसूत्यै हृत्यै नमोऽस्तु रमणीय गुणानवायै शत्यै नमोऽस्तु शतपत्र निकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभारना ना। नमोऽस्तु तु दधि जन्म भूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापर शाङ्गायुधवल्लभायै नमोस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसि स्थितायै नमोऽस्तु लक्ष्म्यै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोस्तु, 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 नमोस्तु कान्त्यै कमलेक्षणा नमोऽस्तु भूत्यै भुवन प्रसूत्यै नमोस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदान विभवानि त्वद्वन्दनानि दुरिता निशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति भजनाङ्गमानसैः त्वा मुरारि हृदयेश्वरीम् हजे सरसि जनिलये सरोज हस्ते धल तमांशुक भगवति हरिवल्लभे मनोग्ने त्रिभुवन भूतिकरि प्रसीद मह्यम् दिग्धस्थिभिः कनक स्वर्वाहिनी प्रात िपुत्री कमले कमलाक्षवल्लभे त्वम् करुणा पूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनाम् प्रथमम् पात्रमकृत्रिमन्दयायाः देवी प्रसीद जगदीश्वरि लोकमातः कल्याणगात्रिकमले क्षणजीवनाथे दारिद्र्यभीतिहृदयं शरणागतम् माम् आलोकय प्रतिदिनं सदयैरपाङ्गै स्तुवन्ति ये स्तुतिभिरमुरन्वहम् तयिमयीं त्रिभुवनमातरं रमा गुणाधिगा गुरुतरभाग्यभाजिना भवन्ति ते हुविभुधभाविताशया इति श्रीमच्छङ्कराचार्य कृतश्रीकनकधारास्तोत्रं सम्पूर्णम्